नमस्काराः। अद्य वैयाकरणभूषणसारस्य धात्वर्थप्रकरणे 12 पाठः। एप्रिल् मासस्य 4 दिनाङ्कः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। श्रीलक्ष्मीरमणं नौमि गौरीरमणरूपिणं स्फोटरूपं यतः सर्वं जगदेतद्विवर्तते। कृदन्तेषु भावनायाः प्रतीतिः अस्ति वा न वा इति अस्माभिः अधीयमानमासीत्। कृदन्ते विशिष्य भावकृदन्तस्थले यथा घञादिषु धातुना साध्यरूपेण क्रियायाः भानं भवति, घञादिप्रत्ययैः सिद्धरूपेण क्रियायाः भानं भवति इति सिद्धान्तः। अत एव कारिका उच्यते आख्यातशब्दे भागाभ्यां साध्यसाधनरूपता प्रकल्पिता यथाशास्त्रे स घञादिष्वपि क्रमः इति। अर्थात् यत्र तिङन्तद्वयस्थले पचति भवति अथवा पश्यमृगो धावति इत्यादिषु भागाभ्यां नाम तिङन्तद्वयेन साध्यसाधनरूपता एकेन तिङन्तेन साध्यरूपा क्रिया बोध्यते, अपरेण च साधनरूपा क्रिया बोध्यते। एवं घञादिष्वपि प्रकृतिभागेन साध्यक्रिया प्रत्ययभागेन सिद्धक्रिया इति सिद्धान्तः। साध्यत्वं दृष्टं क्रियान्तराकाङ्क्षा अनुत्थापकत्वं साध्यत्वं कारकत्वेन अन्वयित्वं तु साधनत्वं तदेव सिद्धक्रिया इत्यपि उच्यते। तत्र घयन्ते साध्यक्रिया प्रतीतौ किं प्रमाणम् इति मीमांसकैः पृच्छ्यते। यतोहि मीमांसकैर्वा नैयायिकैर्वा कृदन्तस्थले कृदन्तेन कारकान्वयः नाङ्गीक्रियते। तत्र कर्तृकर्मणोः कृति इति सूत्रमेव प्रमाणम्। यतोहि तेन सूत्रेण स्पष्टं कृद्योगे कर्तृकर्मणोः षष्ठी विभक्तिः विधीयते, यथा ओदनस्य पाकः इत्यादिषु। अत्र मीमांसकैरुच्यते अध्याहृतक्रियया अन्वयः भवतु इति। अर्थात् ओदनस्य पाकः भवति, भविष्यति इत्यादि, अस्ति इत्यादि किमपि क्रिया अध्याह्रियते, तेन तिङन्तेन अन्वयः भवतु कर्मषष्ठ्याः, न तु कृदन्तेन इति। तत्तु न शक्यते। यतोहि कर्तृकर्मणोः कृति इत्यनेन स्पष्टं कृद्योगे षष्ठी विधीयते, न तु तिङन्तेन योगे। किञ्च न लोकाव्ये निष्ठा खलर्थतृणाम् इति निषेधसूत्रेण लादेशे षष्ठी निषिध्यते। तिङन्ताः तिङ् प्रत्ययाः सर्वेपि लादेशाः, अतः तेन योगे षष्ठ्याः निषेधः एव स्यात्, न तु षष्ठ्याः प्रवृत्तिः। अतः अत्र पाकः इति घयन्ते यः पच धातुः तेनैव कर्मणः अन्वयः वक्तव्यः। सर्वेषां कारकाणां कृदन्तैरपि अन्वयः भवति इति वैयाकरणसिद्धान्तः। काष्ठैः पचति इतिवत् काष्ठैः पाकः, स्थाल्यां पचति इति यथा तथा स्थाल्यां पाकः इत्यादि सर्वत्रापि कृदन्तस्थले धातुना साध्यक्रिया बोध्यते, तया साध्यक्रियया कारकाणाम् अन्वयः भवति इति सिद्धान्तः। तदेव अग्रेपि प्रतिपाद्यते। एवं फलांशोऽपि धातुना असत्त्वावस्थापन्नः एव उच्यते। धात्वर्थः व्यापारः फलञ्च उभयमपि साध्यत्वेन विवक्ष्यते। अत एव स्तोकं पचति इतिवत् स्तोकं पाकः इति उपपद्यते इति। अत्र स्तोकं पचति इति प्रयोगः। स्तोकं यथा भवति तथा पचति इति। अर्थात् स्तोकं नाम अल्पम् इत्यर्थः। तत्र क्रियाविशेषणं स्तोकम् इति क्रियाविशेषणं, क्रियाविशेषणानां कर्मत्वं क्लीबता च इति वार्तिककारेण उच्यते। अतः यत्र यत्र क्रियायाः विशेषणं भवति, शीघ्रं लिखति, मन्दं वदति इत्यादि, तत्र सर्वत्र क्रियाविशेषणस्य कर्मत्वम् उच्यते, क्लीबता च उच्यते, कर्म च फलाश्रयः। अतः फलं स्तोकं नाम अल्पं यथा भवति तथा पाकक्रिया इति अर्थः। तत्र स्तोकपदार्थस्य फले नाम धात्वर्थे फले अन्वयः अङ्गीक्रियते। एवमेव स्तोकं पाकः इत्यपि प्रयोगः अस्ति। तत्र साध्यस्य फलस्यैव अल्पत्वं विवक्ष्यते।
स्तोकं पाकः इत्यत्रापि समानरीत्या धात्वर्थः यत् फलं तस्य आश्रयत्वेन स्तोकस्य कर्मत्वं स्तोकं पाकः इति प्रयोगः अपि उपपद्यते। एवं फलांशोऽपि धातुना असत्त्वावस्थापन्नः एव उच्यते। अत एव स्तोकं पचति इतिवत् स्तोकं पाकः इत्यपि उपपद्यते इति। एतदेव स्पष्टयति। पूर्वं किमुक्तम्? आख्यातशब्दे भागाभ्यां साध्यसाधनरूपता प्रकल्पिता यथा शास्त्रे सघन्यादिष्वपि क्रमः इत्युक्तम्। तत्रैव अनुवर्तयति। साध्यत्वेन क्रिया तत्र धातुरूपनिबन्धना सिद्धभावस्तु यस्तस्याः सघन्यादिनिबन्धनः। तत्र क्रिया साध्यत्वेन धातुरूपनिबन्धना तस्याः यः सिद्धभावः स तु घन्यादिनिबन्धनः। तत्र नाम घयादिषु इति उक्तं। तत्र नाम भावकृदन्तस्थले साध्यत्वेन क्रिया धातुना उच्यते, सिद्धक्रिया तु घयादिप्रत्ययेन उच्यते इति। न च घन्यादिभिः सिद्धत्वेन अभिधाने मानाभावः। अस्तु, धातुना साध्यरूपेण क्रिया बोध्यते इत्यत्र प्रमाणं प्रदर्शितं। कर्तृकर्मणोः कृति इति सूत्रम्, ओदनस्य पाकः इत्यादि प्रयोगाश्च प्रमाणत्वेन प्रदर्शिताः। घन्यादिभिः सिद्धत्वेन क्रिया अभिधीयते इत्यत्र किं प्रमाणम् इति चेत् पाकः इत्युक्ते भवति नष्टो वा इत्यादि आकाङ्क्षा उत्थापनस्यैव मानत्वात्। सिद्धक्रिया साध्यक्रिया नाम किं? यत्र क्रियान्तर आकाङ्क्षा नोत्पद्यते सा साध्यक्रिया, यत्र तु क्रियान्तर आकाङ्क्षा उत्पद्यते सा सिद्धक्रिया। यदा पाकः इत्युच्यते तदा क्रियाविषयिणी आकाङ्क्षा उत्पद्यते। पाकः नाम काकः भवति इति वर्तमानत्वं वा, पाकः नष्टः इति भूतत्वं वा, पाकः भविष्यति इति वा इति क्रियाविषयिणी आकाङ्क्षा उत्पद्यते। तदेव मानम्। धातूपस्थाप्यायां तदसम्भवस्य उक्तत्वात्। धातुना या क्रिया उपस्थाप्यते सा तु साध्यक्रिया इति उक्तमस्ति। तथा सति क्रियान्तर आकाङ्क्षाम् उत्पादयितुं सिद्धरूपेण क्रियायाः भानम् अपेक्षितम् इति। न च घन्यादिभिः सिद्धत्वेन अभिधाने मानाभावः। पाकः इत्युक्ते भवति नष्टो वा इत्यादि आकाङ्क्षोत्थापनस्यैव मानत्वात्। धातूपस्थाप्यायां तदसम्भवस्य उक्तत्वात्। स्तोकः पाकः इत्यनापत्तेश्च। स्तोकः पाकः इत्यपि प्रयोगः अस्ति। स्तोकं पाकः इति यथा प्रयोगः, एवं स्तोकः पाकः इत्यपि प्रयोगः अस्ति। एतत्तु कदा भवति? यदा धातुना क्षम्यतां, यदा घन्या सिद्धक्रिया उच्यते तदैव स्तोकः पाकः इति सम्भवति। तस्मात् धात्वर्थान्वये स्तोकादिशब्देभ्यो द्वितीया, घन्यर्थान्वये प्रथमा पुल्लिङ्गता चेति। एवं प्रयोगद्वयमपि विद्यते। स्तोकं पाकः इत्यत्र कथं? धात्वर्थेन साध्यभावापन्नेन फलेन स्तोकपदार्थस्य अन्वयः, क्रियाविशेषणत्वात् कर्मत्वं क्लीबता च, अतः द्वितीया विभक्तिः स्तोकं पाकः इति। स्तोकः पाकः इत्यत्र तु घञ् प्रत्ययार्थेन सिद्धेन फलेन अन्वयः। अत्र उक्तं पाकः इत्यत्र पच धातोः विक्लिप्तिः तदनुकूलव्यापारः अर्थः। घञ् प्रत्ययस्यापि स एव अर्थः। भावो नाम धात्वर्थः। भावे यः प्रत्ययः विहितः सः धात्वर्थमेव बोधयति। किन्तु कः भेदः इति चेत् अयमेव भेदः। धातुना उपस्थाप्यमाना क्रिया नाम व्यापारः फलञ्च साध्यक्रिया इत्युच्यते। घञ् प्रत्ययेन यः व्यापारः यच्च फलम् उच्यते तत् सिद्धरूपेण उच्यते। एवञ्च यत्र घञ् प्रत्ययार्थेन सिद्धेन फलेन अन्वयः भवति स्तोकशब्दस्य, तत्र समानाधिकरण्यात् प्रथमा विभक्तिः स्तोकः पाकः। प्रथमा विभक्तिः पुल्लिङ्गत्वं। पाकः इति पुंसि, घञ् घञजपाः पुंसि इत्यनेन पुंस्त्वम्, एवं स्तोकः इत्यस्यापि पुंस्त्वम्। एवं द्विविधः प्रयोगः अस्ति, स्तोकं पाकः, स्तोकः पाकः इति। Good afternoon, Soumya.
Yeah. प्रश्नः अस्ति वा? I cannot hear you. Your voice. I think you muted. Yes. न श्रूयते. Are you speaking? I heard you a bit in the beginning, but then I lost it. Now, ma'am? Yeah. Tell me. Yeah, श्रूयते, वदतु. Muted again. Maybe you can try unmuting yourself now. Okay, so the question here. Okay, I'll come to your question. Yes, Nandakumar Mohoday. Madam, can you explain this Siddhakriya and Sadhyakriya a little bit more? And this, since I joined later, if it's inappropriate to ask at this point, please pardon me. This Ghanya also I didn't understand. Yeah, I mean, we did this earlier, so I rather went through it quickly because we did it. So I'll come back. Yes, I'll explain again. Okay. See, Kriya or action is of two kinds. We call one as Sadhya Kriya and the other as Siddha Kriya. So Sadhya Kriya, Kriyantara Akanksha Anupthapakatvam Sadhyatvam. So there, in which a Kriya does not give rise to an Akanksha, a requirement for another Kriya for completion of its meaning, is called Sadhya Kriya. That is, when we say Pachati, we don't ask any questions related to other action. So Pachati ityukte ke kaha के प्रश्नाः उद्भवन्ति, कः पचति, किं पचति, केन पचति, कुत्र पचति इत्यादि कारकाकांक्षा भवति. So there is akanksha. So always akanksha is the requirement of something else to complete its meaning. So yatra pachati iti prayogah bhavati tada prashnaः क्रियाविषयकाः न भवन्ति. We do not ask any other action related to pachati. The action is already there. So we ask questions related to the sadhana, which is the karakas. So we ask kaha pachati, kim pachati, kutra ityadi prashnaah bhavanti. Etadeva kriyantara akanksha anupthapakatvam. Kriyantaram nama anya kriya kriyantaram. Kriyantarasya akanksha yatra na bhavati tadrishi kriya sadhya kriya ityuchyate. Yatra tu siddha kriya asti तत्र क्रियान्तरस्य आकांक्षा भवति. यथा पाठः अथवा पाकः, पाठः पाकः इत्यादि घञ् प्रत्ययान्ताः शब्दाः. भावार्थे घञ् प्रत्ययः विधीयते भावे इति सूत्रेण. भावो नाम कः? भावो नाम धात्वर्थः. धातुना यः अर्थः बोध्यते, फलानुकूलः व्यापारः, स एव अर्थः प्रत्ययेनापि बोध्यते. तर्हि कः भेदः इति चेत् तत्र भाष्यकारेण उच्यते कृतभिहितः भावः द्रव्यवत् प्रकाशते. अर्थात् कृत् प्रत्ययेन यत्र भावः नाम क्रिया उच्यते तत्र सिद्धरूपेण तस्याः भानं. सिद्धरूपं नाम किं? तत् सिद्धरूपा क्रिया अन्यायाः क्रियायाः आकांक्षाम् उत्थापयति. यथा पाठः इत्युक्ते किं पृच्छामः? पाठः किं? पाठः पठितः वा, पठिष्यते वा, किम्? एवमेव पाकः भवति, भविष्यति, अभूत् इत्येवं क्रियान्तरस्य आकांक्षा उदेति. अतः अत्र सिद्धक्रिया इत्युच्यते. एवं तिङन्तस्थले साध्यक्रियायाः प्राधान्यं, कृदन्तस्थले सिद्धक्रियायाः प्राधान्यम् इति सिद्धान्तः. अत्र प्रश्नः अन्येन पृष्टः, अत्रैव क्रियाद्वयमपि अस्ति चेत् एकत्र क्रियान्तर आकांक्षा अस्ति अन्यत्र नास्ति इति कथं वक्तुं शक्यते इति चेत्
पाकः इत्यत्र क्रियाद्वयमपि अस्ति, अर्थात् साध्यक्रिया धातुना साध्यक्रिया बोध्यते प्रत्ययेन सिद्धक्रिया इति, किन्तु तत्र सिद्धक्रियायाः एव प्राधान्यं, प्रकृतिप्रत्ययार्थयोः प्रत्ययार्थः प्रधानम्, अतः पाकः इत्युक्ते प्राधान्येन सिद्धक्रिया एव बोध्यते, अत एव पाकः इत्यस्य अन्येन अन्यया क्रियया कारकत्वेन अन्वयः भवति। पाकः अस्ति, पाकं करोमि, पाकेन किमपि क्रियते, अथवा पाकाय शाकानि इत्येवं कारकत्वेन अन्वयः भवति, यतोहि घयन्तपदेन यद्यपि तत्र भागद्वयमस्ति, धातुना साध्यक्रिया बोध्यते प्रत्ययेन सिद्धक्रिया बोध्यते, तथापि प्राधान्यं सिद्धक्रियायाः, अतः सिद्धक्रियायाः एव अन्यत्र अन्वयः प्रदर्शयितुं शक्यः। You cannot demonstrate the साध्यक्रिया in paka independently, because when we say paka, when we use any ghayanta, it is the siddha kriya which is pradhana, but the sadhya kriya is still there because you are, see, paka itself is a karaka. Say for example, when I say odanasya pakam karomi, okay, so let's take a tinganta prayoga, odanam pachami. There it is very clear, odana is the karma and paka is the kriya. Pachadhatu gets the kriya, so odana is the karma. When I say odanasya pakam karomi, you can see that paka has anvaya to both sides. Okay, when I'm saying pakam karomi, so the paka padartha is a karma for the kru dhatu. But when I say odanasya pakaha, odanasya pakam karomi, the odana part there is again a karaka for paka, as in the pach dhatu portion of the paka can act as the kriya for other karakas, as the ashraya for the other karakas. That is why you can associate the other karakas with the kridanta, and the kridanta itself can act as a karaka for the kriya of the tinganta, of other tingantas. Okay, so both the dual behavior is exhibited in case of such kridantas. When I say odanasya pakam karomi, the ghai pratyaya portion which represents siddha kriya, which is pradhana in the paka, so it allows the word to act as a karaka for other kriya, which is kriyantara akanksha uthapakata. Whereas the dhatu portion, it does not have any other kriya as the akanksha, but it has the akanksha for the karakas, so it allows being connected to other karakas like odana. So in odanasya pakam karomi, so the odana is the karma for the sadhya kriya represented by pachadhatu, whereas the paka kriya itself, as represented by the ghai pratyaya, that is the karma karaka for the action represented by the kru dhatu. Is that clear? Yes, ma'am. Thank you very much. Now I got it. Yeah. It is true, pachati is the sadhya form and pakaha is the siddha form in the sense, in pachati sadhya kriyayaha pradhanyam, in paka siddha kriyayaha pradhanyam, kintu pakaha ityatra न केवलं सिद्धक्रिया साध्यक्रिया अपि अस्ति, सिद्धक्रिया अपि अस्ति, सिद्धक्रियायाः प्राधान्यं किन्तु धातुभागेन साध्यक्रिया अपि उच्यते. So that is the key point here. Yes, Nandakumar. So what I understand is the siddha sadhya difference does not depend absolutely on the verb, but the way in which that verb is used. See, the verb always represents sadhya kriya. The verb always represents sadhya kriya. It's only the pratyaya. In case of tinganta, it is pradhana. There is no other kriya at all. Whereas in case of a kridanta, if the pratyaya represents the siddha form, that will override the sadhya form because pratyayartha is pradhana. So the dhatu always represents the sadhya kriya only. Oh, okay. That is why it allows the relation with other karakas. It allows other dravyas to be connected to it. Okay. So dhatu is different from the verb. Yes, I mean so I prefer to use dhatu because verb could be used as a substitute for kriya pada or whatever. So the verb root is dhatu, the root of the verb.
we will take it as dhatu. So wherever we have a dhatu, there is sadhya kriya, and because of the sadhya kriya, you can link other karakas to it. If tingantas, it is the dhatu, dhatvartha, which is vyapara, which is pradhana. So there is no other vyapara there. So sadhya kriyayaha pradhanyam. Whereas in case of kridantas, the pratyayartha will take precedence. So whether if the pratyayartha is karta, as in pachakaha, so there also in odanasya pachakaha. So there odana is karma to the kriya represented by the pachadhatu, and then pachakaha is the pratyayartha is the karta. So odanasya pachakaha agacchati ityukte. So from pachaka we have two senses. One is pachakaha agacchati. So pachaka, the karta is the cook is the karta for say agacchati, or maybe I can say odanasya pachakam pashyami. So the pachaka, the cook, is the karma for darshana kriya. Okay, so the cook as represented by the aka, the nul pratyaya, is the karma for darshana kriya, but he is the karta also. Karta for what? For the paka kriya. So the cook is the karta for the paka kriya, and he is the karma for the darshana kriya. Darshana kriya is represented by the pashyami, the dhatu in pashyami, whereas the paka kriya is represented by the dhatu there itself in pach. Okay, otherwise you cannot have him as the karta. Karta for what? What is the kriya? If the dhatu does not represent sadhya kriya, you cannot have the karta at all. That is what he is going to say next, that it is not possible to have. He also told earlier that you cannot have the krit pratyayas in the sense of different karakas unless the bhavana is vachya by the dhatu. Okay, clear? Any other questions? So atra, yes, Prakash, you have a question? A mistake, sorry. So stokam pakaha iti prayoge stokam iti kriya visheshanam tada tu stoka padarthasya dhatvartha phalena अन्वयः तदा कर्मत्वं क्लीबता नाम नपुंसकत्वं च भवति यदा तु स्तोकः पाकः इति प्रयोगः तत्र प्रत्ययार्थेन फलेन अन्वयः प्रथमा विभक्तिः पुंस्त्वं च भवति अतः द्विविधायाः क्रियायाः अपि भानं कृत् प्रत्ययस्थले अर्थात् घयादिस्थले भवति न च घन्यादिभिः सिद्धत्वेन अभिधाने मानाभावः पाकः इत्युक्ते भवति नष्टो वा इत्याद्याकाङ्क्षा उत्थापनस्यैव मानत्वात् धातूपस्थाप्यायां तदसम्भवस्य उक्तत्वात् स्तोकः पाकः इति अनापत्तेश्च तस्मात् धात्वर्थान्वये स्तोकादिशब्देभ्यो द्वितीया घन्यर्थान्वये प्रथमा पुल्लिङ्गता चेति तत्सिद्धये घन्यादेः शक्तिः उपेया अतः घै प्रत्ययान्तस्य अपि अर्थः अस्ति शक्तिः नाम पदार्थवाचकत्वम् अस्ति कं पदार्थं बोधयति सिद्धरूपेण क्रियां भावं बोधयति एतत् किमर्थम् उच्यते एतेन घन्यादीनां प्रयोगसाधुतामात्रम् इति नैयायिकनव्योक्तम् अपास्तम् तत्र नैयायिकाः वदन्ति घञ् प्रत्ययः निरर्थकः भावे इति उच्यते किन्तु तस्य वस्तुतः अर्थः नास्ति यतोहि भावः नाम धात्वर्थः धातुना एव बोध्यते एवं सति उक्तार्थानाम् अप्रयोगः इति कारणेन तस्यैव अर्थस्य घञ् प्रत्ययेन किमर्थं वाच्यत्वम् अङ्गीकर्तव्यम् अतः घञ् प्रत्ययः निरर्थकः किमर्थं तर्हि क्रियते साधुत्वमात्र प्रयोजकः साधुत्वम् अपेक्षितम् यतोहि घञ् प्रत्ययं विना तस्य प्रातिपदिकत्वं न सिद्ध्यति तद्विना सुप्रत्ययाः योजयितुं न शक्याः पदत्वं न सिद्ध्यति अतः प्रयोगसाधुतामात्रम् इति नैयायिकनव्योक्तम् अपास्तम् किमुक्तं घञादेः शक्तिः उपेय नो चेत् स्तोकः पाकः इत्यादयः प्रयोगाः न सम्भवन्ति अतः न च घञन्तशक्त्युपस्थाप्यन्वये स्तोकः पाकः इति भवति इति वाच्यम् तदा नैयायिकैः किमुच्यते अस्तु तर्हि घञ् प्रत्ययस्य
सिद्धरूपक्रियावाचकत्वम् इति मास्तु घयन्तस्य शक्तिम् अङ्गीकुर्मः। घञ् प्रत्ययान्तः यः शब्दः तस्य वाचकत्वम् अङ्गीकुर्मः, न तु केवलस्य प्रत्ययस्य। न च घञन्तशक्त्युपस्थाप्य अन्वये स्तोकः पाकः इति भवति इति वाच्यम्। घयन्त आनुपूर्व्याः शक्त्यचावच्छेदकत्वे गौरवात् अनुशासनाच्च घन्यादेरेव तथा शक्तिकल्पनात्। यदि प्रत्येकं घयन्तस्य शक्तिः अङ्गीक्रियते तर्हि अनन्ताः घयन्ताः। So if you are saying each ghayanta has shakti to represent a particular meaning, there are infinite number of ghayantas. Atah sarveshamapi shakyatavachedakam angit kartavyam. घयन्त आनुपूर्व्याः शक्यतावच्छेदकत्वे गौरवात्। तदपेक्षया घञ् प्रत्ययस्यैव शक्तिः। कुत्र शक्तिः? भावे शक्तिः। भावो नाम धात्वर्थः। स्वसमभिव्राहृतधातोः सिद्धरूपां क्रियां बोधयति इति घञ् प्रत्ययस्यैव शक्तिः अङ्गीक्रियते चेत् लाघवम्। अनुशासनाच्च अपि च साक्षात् पाणिनिनैव भावे इति अनुशासनं सूत्रं क्रियते। किमर्थं वा? यदि निरर्थकं तर्हि भावे इति किमर्थं पाणिनिना कर्तव्यम्? साक्षात् तेन अर्थः उच्यते। अतः गौरवात् अनुशासनाच्च घन्यादेरेव तथा शक्तिकल्पनात्। अतः घञ् प्रत्ययस्यैव सिद्धरूपक्रियायाः सिद्धरूपक्रियाबोधने शक्तिः इति दिक्। एवञ्च घञ् शक्त्यभिप्रायेण कृदभिहितः इति भाष्यम्। अतो न तद्विरोधः। भाष्यकारेण किमुच्यते? कृदभिहितो भावो द्रव्यवत् प्रकाशते। अर्थात् कृत् प्रत्ययेन नाम घञादिभिः यः भावः व्यापारः अभिहितः सः द्रव्यवत् नाम साधनरूपेण सिद्धरूपेण भासते इति महाभाष्यम्। तत्रैव धातुभागेन साध्यक्रियायाः भानमस्ति, किन्तु प्रत्ययभागेन या क्रिया यो भावः उच्यते सः सिद्धभावं सिद्धरूपम् आपन्नः इति भाष्यम्। अतः न तद्विरोधः इति भावः। अतः कृदन्तस्थले धातुना असत्वभूतस्य भावस्य प्रतीतौ न भाष्यविरोधः। कथमारब्धम्? यदि कृदन्तस्थलेऽपि धातुना साध्यावस्था क्रिया उच्यते इति चेत् कृदभिहितो भावो द्रव्यवत् प्रकाशते इति भाष्येण विरोधः किल इति आरब्धम्। नास्ति विरोधः। कृदभिहितः इत्युक्ते कृत् प्रत्ययेन घञादिना अभिहितः भावः एव द्रव्यवत् प्रकाशते, न तु धातुना अभिहितः भावः। अतः धातुना उभयत्र तिङन्तस्थले कृदन्तस्थले सर्वत्रापि धातुना असत्वभूतस्य भावस्यैव प्रतीतिः इति सिद्धान्तः। अवगतं? प्रश्नाः सन्ति? अग्रे गच्छामः। ननु कारकाणां भावनान्वयनियमे एव पाकः इत्यत्रापि कर्मषष्ठ्यनुसारेण भावनायाः वाच्यत्वं सिद्ध्येत्। स एव कुतः इति आशङ्कां समाधत्ते इति अग्रिमकारिकयोः द्वयोः कारिकयोः अवतरणम्। 16-17 कारिके तयोः अवतरणत्वेन उच्यते। इदं मीमांसकैरुच्यते कारकाणां साध्यक्रियायामेव अन्वयः भवति इति नियमः कुतः अङ्गीकरणीयः? अस्माभिः किमुक्तम्? ओदनस्य पाकः इत्यत्र षष्ठी विभक्तिः अस्ति। सा च षष्ठी कर्मणि षष्ठी कर्तकर्मणोः कृति इत्यनेन कृद्योगे उच्यते। तत्र कृद्योगे नाम पाकः इत्यादिषु धातुना साध्यक्रियायाः भानम् अपेक्षितं, तदैव कारकस्य अन्वयः सम्भवति इति उक्तम्। किन्तु सः नियमः कुतः अङ्गीकर्तव्यः? धात्वर्थफले कारकाणाम् अन्वयः भवतु इति कश्चित् पूर्वपक्षः उच्यते। तदा
क्रिया कारिकाद्वयेन क्रियायाः अपेक्षा. So he enlists all karyas which are compulsorily associated with kriya. संबोधनान्तं कृत्वोर्थाः कारकं प्रथमो वतिः धातु संबंधाधिकार निष्पन्नम् असमस्तनन्य तथा यस्य च भावेन षष्ठी चेत्युदितं द्वयं साधुत्वम् अष्टकस्यास्य क्रिययैवावधार्यताम्. तत्र अष्टौ पदार्थाः उक्ताः. संबोधनान्तं कृत्वोर्थाः कारकं प्रथमः वतिः धातु संबंधाधिकार निष्पन्नम् असमस्तनन्य यस्य च भावेन भावलक्षणं षष्ठी च अनादरे. अस्य अष्टकस्य एतेषाम् अष्टानाम् अपि क्रियया एव साधुत्वं क्रियया अन्वये एव साधुत्वं संभवति इति अवधार्यताम् अवगच्छतु इत्यर्थः. कथम् इति प्रत्येकं सः प्रतिपादयति. कथं प्रत्येकं एतेषां सर्वेषामपि क्रियया अन्वयः इति. संबोधनान्तं संबोधनान्तस्य क्रियायाम् अन्वयः कथं. त्वं ब्रूहि देवदत्त इत्यादौ निघात अनुरोधात्. समानवाक्ये निघात युष्मदस्मदादेशाः इत्यनेन समानवाक्ये एव तन्नियमात्. किमुच्यते त्वं ब्रूहि देवदत्त इति प्रयोगः. तत्र देवदत्त इति संबोधन विभक्त्यन्तम् अस्ति. तत्र एकं सूत्रमस्ति सामन्त्रितम् इति. एकवचनं सम्बुद्धिः सामन्त्रितं. संबोधने या प्रथमा तदन्तम् आमन्त्रितसंज्ञं स्यात्. संबोधन प्रथमा विभक्तिः तदन्तानि रूपाणि आमन्त्रितम् इति उच्यन्ते. आमन्त्रितम् इति काचित् संज्ञा अन्वर्थसंज्ञा. संबोधने आमन्त्रणं नाम आह्वानम्. आह्वाने या विभक्तिः उपयुज्यते नाम संबोधन प्रथमा विभक्तिः तदन्तम् आमन्त्रितसंज्ञां प्राप्नोति. तस्याः संज्ञायाः किं फलम्. आमन्त्रितस्य च इति सूत्रमस्ति त्रिपाद्यां. तेन किमुच्यते पदात् परस्य अपादादिस्थस्य सर्वस्य आमन्त्रितस्य अनुदात्तं स्यात् इति. आमन्त्रितं नाम संबोधन प्रथमान्तस्य अनुदात्तस्वरः विधीयते. निघातः इत्युक्ते अनुदात्तः. स्वरविषये अयं शब्दः उपयुज्यते. निघातः नाम अनुदात्तः. आमन्त्रितस्य अनुदात्तं स्यात् इति अनेन सूत्रेण उच्यते. सामन्त्रितम् इति सूत्रेण संबोधनप्रथमान्तस्य आमन्त्रितसंज्ञा विधीयते. अनेन सूत्रेण आमन्त्रितस्य च इति सूत्रेण आमन्त्रितस्य निघातः नाम अनुदात्तस्वरः विधीयते. स च कुत्र भवति. समानवाक्ये निघात युष्मदस्मदादेशाः इति वार्तिककारस्य उक्तिः. यत्र एकमेव वाक्यं तत्रैव निघात युष्मदस्मदादेशाः. निघातः अनुदात्तस्वरः युष्मदस्मदादेशाः. युष्मच्छब्दस्य अस्मच्छब्दस्य च केचन आदेशाः विधीयन्ते. ते सर्वे अपि समानवाक्ये एव भवन्ति इति नियमः. तर्हि किं जातं. त्वं ब्रूहि देवदत्त इति एकमेव वाक्यम्. एकवाक्यता कथं. वाक्यं नाम किम्. एकतिङ् वाक्यं. सो एकतिङ् प्रधानं वाक्यम्. एकतिङन्तविशेष्यकं वाक्यम् इति पूर्वमपि दृष्टम्. अर्थात् तिङन्तं विशेष्यं तत्र अन्येषां सर्वेषामपि पदार्थानां विशेषणत्वेन अन्वयः. तदैव एकवाक्यता सम्भवति. यदि संबोधनान्तार्थस्य क्रियायाम् अन्वयः नास्ति तर्हि एकवाक्यता न स्यात्. देन् दिस् वुड् नाट् बिकम् ए समानवाक्य. वाट् इस् द डेफिनेशन् आफ् ए वाक्य. एकतिङ् वाक्यं. तस्य कोऽर्थः एकतिङन्तविशेष्यकं वाक्यं. वाक्ये एकं तिङन्तं प्रधानं भवति. अन्ये सर्वेपि अर्थाः तत्र विशेषणत्वेन अन्वयं प्राप्नुवन्ति. अतः अत्र देवदत्त इति आमन्त्रितस्यापि क्रियया सह अन्वयः भवेदेव. यदि क्रियया अन्वयः नास्ति तर्हि एकवाक्यता न स्यात्. तर्हि समानवाक्ये निघात युष्मदस्मदादेशाः इति नियमात् अत्र निघातः न स्यात्. अतः उक्तं च वाक्यपदीये संबोधनपदं यच्च तत् क्रियायां विशेषणं व्रजानि देवदत्तेति निघातोऽत्र तथा सति. वाक्यपदीयस्य द्वितीयकाण्डे इयङ्कारिका संबोधनपदं
स्वार्थद्वारा धातूपस्थाप्य भावनारूपक्रियायां व्यधिकरणविशेषणं भवति. इट् नीड् नाट् बि समानाधिकरण. यद्यपि पाहि राम इत्युक्ते रामस्य पाहि इत्यत्र समानाधिकरण्येन अन्वयः, किन्तु सर्वत्र तथा नास्ति. देवदत्त अहं व्रजामि, अत्र देवदत्तपदार्थस्य व्रजधातोः अर्थस्य गमनस्य च समानाधिकरण्यं नास्ति. अतः देवदत्तः गमनकर्ता न, अतः अत्र व्यधिकरणत्वेन वा विशेषणं भवति. अर्थात् क्रियायां विशेषणं. संबोधनपदं यच्च तत् क्रियायां विशेषणं. व्रजानि देवदत्तेति निघातोऽत्र तथा सति. तथा सत्येव नाम क्रियायां विशेषणत्वे अङ्गीकृते एव तत्र निघातः नाम अनुदात्तस्वरः भवति. निघातदर्शनमेव क्रियायाम् अन्वये प्रमाणं भवति इत्यर्थः. अत एव वाक्यपदीय पुनः तृतीयकाण्डे उच्यते सिद्धस्य अभिमुखीभावमात्रं सम्बोधनं विदुः. सम्बोधनं नाम किं? सिद्धस्य नाम कस्यचित् द्रव्यस्य अभिमुखीभावः. कश्चित् राम इति कदा आह्वयामः? रामः कुत्रचिदस्ति, अस्माकम् अभिमुखीकरणं सम्बोधनस्य प्रयोजनम्. अस्माकं दिशि तस्य लक्ष्यस्य आकर्षणमेव प्रयोजनं. सिद्धस्य अभिमुखीभावमात्रं सम्बोधनं विदुः. किमर्थं तत् क्रियते? प्राप्ताभिमुख्यो ह्यर्थात्मा क्रियासु विनियुज्यते. केवलम् आह्वानेन किं प्रयोजनं? सः यदा अभिमुखी भवति तदा कुत्रापि क्रियायां विनियोगः क्रियते. यथा राम इति आह्वयामः चेत् मां रक्ष इति वा पाहि इति वा किञ्चित् क्रियायां तस्य विनियोगः भवति. एवमेव हे देवदत्त अहं गच्छामि इत्युक्ते मम गमनरूप क्रियायां तस्य ज्ञानरूपक्रिया अपेक्षिता. तं बोधयितुमेव किल उच्यते. अतः प्राप्ताभिमुख्यः ह्यर्थात्मा. यः आभिमुख्यं प्राप्तः सः क्रियासु विनियुज्यते. तत्र क्रियायां विनियोगः एव प्रयोजनं भवति. अभिमुखीकरणं किमर्थं? केवलं सम्बोधनेन किमपि न सिद्ध्यति. सम्बोधितः अभिमुखीभूतः कुत्रचित् क्रियायां विनियुज्यते. अतः सम्बोधनान्तस्यापि क्रियायाम् अन्वयः भवत्येव इति प्रथमं. सम्बोधनान्तं क्रियया एव साधुत्वं. तत्र निघातादिकं क्रियया अन्वये एव भवति इत्यर्थः. पचति भवति देवदत्त इत्यादौ तु सूत्रभाष्यादिरीत्या एकवाक्यतासत्वात् स्यादेव निघातः. इदानीम् अन्यं प्रयोगं प्रदर्शयति. पचति भवति देवदत्त. हे देवदत्त पचति भवति. पचति भवति इति वाक्यं पूर्वं श्रुतं. कः अर्थः? पाकक्रिया भवति इत्यर्थः. यथा पश्यमृगो धावति इत्यत्र दर्शनक्रियायां धावनक्रिया कर्मत्वेन अन्वेति. मृगकर्तृकं धावनं पश्य इति. एवमत्रापि भवति क्रियायां पचति क्रिया कर्तृत्वेन अन्वेति. पाकक्रिया भवति इत्यर्थः पचति भवति इति वाक्यस्य. अत्र भू धातोः या क्रिया तस्याः प्राधान्यं, पचति इत्यत्र या क्रिया तस्याः विशेषणत्वम् इति. इदानीं हे देवदत्त पचति भवति इत्यादौ तु सूत्रभाष्यादिरीत्या एकवाक्यता सत्वात्. अत्र प्रश्नः एकतिङ्वाक्यम् इति वार्तिककारेण उक्तम्. अत्र तु तिङन्तद्वयमस्ति, पचति भवति. अतः क्रियायाम् अन्वये अङ्गीकृते अपि देवदत्त इति सम्बोधितस्य क्रियायाम् अन्वयः इति अङ्गीकृते अपि एकवाक्यता भावात्. एकवाक्यता नास्ति, वाक्यद्वयमस्ति इत्यतः निघातः न स्यात् इति आशङ्का. तत्र उच्यते सूत्रभाष्यादिरीत्या एकवाक्यता सत्वात्. सूत्रकाररीत्या भाष्यकाररीत्या च अत्र एकवाक्यता अस्त्येव, स्यादेव निघातः. कथं ज्ञायते सूत्रकाररीत्या अत्र एकवाक्यता इति? तिङतिङः इति सूत्रयता तिङन्तानामपि एकवाक्यता स्वीकारात्. सूत्रकारेण सूत्रं निर्मितं तिङतिङः. तिङ् अतिङः. कः अर्थः? अतिङन्तात् पदात् परस्य तिङन्तस्य निघातः भवति. अर्थात्
तिङन्तात् परस्य तिङन्तस्य निघातः मास्तु अतिङन्तात् परस्यैव तिङन्तस्य निघातः भवतु इत्यर्थम् अतिङः इति सूत्रकारेण उच्यते। यदि अस्माभिः उच्यते यदि तिङन्तद्वयमस्ति तर्हि भिन्नं वाक्यं, यदि भिन्नं वाक्यं तर्हि समानवाक्ये निघात युष्मदस्मदादेशाः इत्यनेन निघातस्य प्राप्तिरेव नास्ति, तर्हि अतिङः इति न वक्तव्यम्। यदि तिङन्तद्वयसत्त्वे एकवाक्यता नास्ति, if we are arguing that wherever there are two tingantas there is no ekavakyata, that is they form two separate vakyas, then तिङन्ताद् अन्यस्मिन् तिङन्ते परे वाक्यद्वयम् एकवाक्यता नास्ति, अतः निघातस्य प्राप्तिरेव नास्ति. So there is no possibility of having a निघात. किमर्थं तर्हि अतिङः इति सूत्रकारेण वक्तव्यम् इति चेत् अतिङः इति उक्तवान् इत्यत एव ज्ञायते तिङन्तद्वयसत्त्वे अपि एकवाक्यता भवितुमर्हति। एकं तिङन्तं प्रधानम् अपरं तिङन्तं यत्र गौणं तत्र तिङन्तद्वयस्थले अपि एकवाक्यता भवति। तादृशस्थले तिङतिङः इत्यनेन अतिङन्तात् परस्य निघातं वारयितुम् अतिङः इति पदं सार्थकम्। एवञ्च सूत्रकारमते क्रियाद्वयसत्त्वे अपि एकवाक्यता सम्भवति। भाष्यकारोऽपि बहुवारं साक्षात् वदति, अत एव पश्यमृगो धावति इत्यत्र एकवाक्यता भाष्यकारेण स्वीकृता। तत्र पूर्वमपि दृष्टं। पचति भवति इत्यत्रापि पचादयः क्रियाः भवति क्रियायाः कर्त्र्यो भवन्ति इति भाष्यम्। अर्थात् पच धातुना या क्रिया उच्यते सा भवति क्रियायाः कर्त्री, अर्थात् कारकत्वेन अन्वेति भवति क्रियायाः एव प्राधान्यं, तत्रापि एकवाक्यता इति भाष्यकारेण अङ्गीक्रियते। एकतिङ् वाक्यम् इति वदतां वार्तिककाराणां मते परं न। सो सूत्रकाररीत्या तिङन्तद्वयसत्त्वेपि एकवाक्यता भवितुमर्हति, भाष्यकाररीत्या अपि भवितुमर्हति। वार्तिककारेण तु किमुक्तम् एकतिङ् वाक्यम् इति, अतः तन्मते न स्यात्। वस्तुतस्तु एकतिङ् विशेष्यकं वाक्यम् इति तदभिप्रायस्य पूर्वमपि दृष्टम्। एकतिङ् वाक्यम् इत्यस्य एकतिङन्तप्रधानं वाक्यम् इति अभिप्रायः इति हेलाराजी यादौ। हेलाराजः वाक्यपदीयस्य व्याख्यानकर्ता, अतः तस्य व्याख्याने वैयाकरणभूषणे अस्माभिश्च अयं वैयाकरणभूषणसारः, अस्य पूर्वतनः रूपः वैयाकरणभूषणम् इति बृहत्तरः ग्रन्थः। सो इट् वास् अ लाङ्गर् टेक्स्ट् बै कौण्डभट्ट। अतः तत्र अस्माभिश्च, अस्माभिः नाम कौण्डभट्टेनापि प्रतिपादितत्वात् तन्मते अपि भवत्येव। अतः पचति भवति देवदत्त इत्यत्रापि सम्बोधनान्तस्य क्रियया अन्वयात् निघातः भवत्येव इत्यवधेयम्। इत्येवं सम्बोधनान्तस्य क्रियया अन्वये एव साधुत्वं भवति इति प्रतिपाद्यते। अत्र कश्चित् प्रश्नः, what is the importance of anudata or nighata in these vakyas? Why should there be anudata? See, it is all the anudata, the swara gets pradhanya only in the context of Vedas. Okay, since loke traiswaryam nashtam laukika prayoge ityatah laukika prayogeshu asmabhihi svaranam prasaktihi samarthayitum na shakyate. It is not possible for us to understand the importance of swaras in the context of laukika prakriya. Vedetu sarvamapi avashyakam. So all the Paninian rules, especially those with concern the swaras, they are important for determining the Vedic prakriya. So Vedetu kasya kutra swaraha bhavati iti atyantam mukhyam bhavati. Okay. So wherever they talk of these swaras in the context of Vyakarana, so it should always be understood with regard to the Vedas. Question. Hello? Vadatu. The question is, see, every time Bhushanasara or Paramagumandisa, they want to convince their argument, they quote the Vakyapadiya. Yeah. But why will the Nayayika or the Mimamsa accept Vakyapadiya? Because Vakyapadiya is basically Shabda Brahma Vichara. And the Nayayikas won't accept that.
They don't have to accept that. They have to accept the argument. That's all. Then See, what's the anything. point in trying to argue that my Vakyapadiya says that it's correct? No. See, they quote Vakyapadiya not as pramana. That is not that it is to be taken as pramana. They just quote it as because the Vakyapadiyakara has told that clearly. Okay, if you notice, I don't think there is anywhere where Vakyapadiya is taken as the sole pramana for anything. Always it is backed up by either the sutra or the bhashya. Okay, so obviously, I mean, when the Tarkikas do, they also use their own texts as pramana. Okay, so they say Nyaya Sutra, they quote from Nyaya Bhashya, they quote from other texts, the Nyaya Vartika, and so on. So we obviously we take quotes from our the previous granthas of our parampara. But it is not, yes, what Vakyapadiya says need not be pramana. Okay, so that is why the pramana, yes, is only Sutrakara. Actually, maybe even not Bhashya. So they finally go to, that is why everywhere he tries to bring in the Sutrakara as the pramana. Because Sutrakarasya pramanyam sarvaihi angikriyate. Okay, Bhashyakarasya pramanyam we do take, because for when we are arguing from the point of view of Vyakarana, we do take Bhashya as pramana and we use Vakyapadiya to substantiate what we are saying. See, why they also go back to the previous granthas more than to convince the other granthaka, other darshanikas, it is more to convince our own people, that is the other Vaiyakaranas, that what Kaunda Bhatta is saying. See, that is one thing you should remember. If Kaunda Bhatta says something on his own, the Vaiyakaranas themselves will question what is the pramana. Okay, Vaiyakaranas themselves will not accept. He is a very recent Vaiyakarana, as in 16th or 17th century. So where are you getting your stuff from? So if Kaunda Bhatta or even Bhattoji Dekshita is telling something on his own, the Vaiyakaranas themselves will not accept. Forget going to the other Shastras. So quoting from Vakyapadiya and the Mahabhashya is for convincing the Vaiyakaranas. So for convincing the Tarkikas, we need additional things. So that is why nowhere does he stop with a single pramana. So he tries to bring in several pramanas. One, say the sutra pramana, what the sutra says, what the bhashya says, what the prayoga says. Everything coming together should give the siddhanta. It is not one thing. So logically it should be correct. It should also be correct according to what the munis have said. Okay. So the Vakyapadiya pramanya is more for the Vaiyakaranas themselves than for the other darshanas, as I understand it. Okay. Any other questions? Because anyway, I don't think, I don't know, Tarkikas might study this text, but Vaiyakarana Bhushanasara is a Vaiyakarana text. It is we who are studying it, not the Tarkikas. Any other questions? So if not, we'll stop it here today with the Moola. Phanibhashita bhashyabdhe shabda kaustubha uddhrataha. So even that is why even Bhattodi Dikshita right at the beginning he resorts to the bhashya, because he has to first prove his own pramanya and then only he can talk about the other things. Phanibhashita bhashyabdhe shabda kaustubha uddhrataha tatra nirnita evartha sankshepeneha kathyate phalavyaparayur dhaturashrayetu tingasmrataha phale pradhanam vyaparastingarthastu visheshanam फलव्यापारयोस्तत्र फले तङ्यक्षिणादयः व्यापारे शप्ष्णमाद्यास्तु द्योतयन्त्याश्रयान्वयम् उत्सर्गोऽयं कर्मकर्तृविषयादौ विपर्ययात् तस्माद्यथोचितं ज्ञेयं द्योतकत्वं यथागमम् व्यापारो भावना सैवोत्पादना सैव च क्रिया कृण्यो कर्मकथापत्तेर्न हि यत्नोऽर्थ इष्यते किन्तु उत्पादनमेवातः कर्मवत्स्याद्यगाद्यपि कर्मकर्तर्यन्यथा तु न भवेत् तदृशेरिव निर्वर्त्ये च विकार्ये च कर्मवद्भाव इष्यते न तु प्राप्ये कर्मणीति सिद्धान्तोऽत्र व्यवस्थितः तस्मात् करोतिर्धातोः स्याद् व्याख्यानन्नत्वसौतिङाम् पक्ववान् कृतवान् पाकं किं कृतं पक्वमित्यपि किं कार्यं पचनीयं चेत्यादि दृष्टं हि कृत्स्वपि किञ्च क्रियावाचकतां विना धातुत्वमेव न
सर्वनामाव्ययादीनां यावादीनां प्रसङ्गतः न हि तत्पाठमात्रेण युक्तमित्याकरे स्फुटम् धात्वर्थत्वं क्रियात्वं चेत् धातुत्वं च क्रियार्थता अन्योन्यसंशयस्पष्टस्तस्मादस्तु यथाकरम् अस्त्यादावपि धर्म्यंशे भाव्येस्त्येव हि भावना अन्यत्राशेषभावात्तु सा तथा न प्रकाशते फलव्यापारयोरेकनिष्ठतायामकर्मकः धातुस्तयोर्धर्मिभेदे सकर्मक उदाहृतः आख्यातशब्दे भागाभ्यां साध्यसाधनरूपता प्रकल्पिता यथा शास्त्रे सघन्यादिष्वपि क्रमः साध्यत्वेन क्रिया तत्र धातुरूपनिबन्धना सिद्धभावस्तु यस्तस्याः सघन्यादिनिबन्धनः सम्बोधनान्तं कृत्वोऽर्थाः कारकं प्रथमोऽवतिः धातुसम्बन्धाधिकारनिष्पन्नमसमस्तनन्य तथा यस्य च भावेन षष्ठी चेत्युदितं द्वयं साधुत्वमष्टकस्यास्य क्रिययैवावधार्यताम् यदि पक्षे विवत्यर्थः कारकञ्चनयादिषु अद्मेति त्यज्यतां तर्हि चतुर्थ्या स्पृहि कल्पना अविग्रहागतादिस्था यथा ग्रामादिकर्मभिः क्रिया सम्बध्यते तद्वत्कृतपूर्व्यादिषु स्थिता कृत्वोऽर्थाः क्त्वातुमुन्वत्स्युः इति चेत् सन्ति हि क्वचित् अतिप्रसङ्गो नोद्भाव्योऽभिधानस्य समाश्रयात् भेद्यभेदकसम्बन्धोपाधिभेदनिबन्धनं साधुत्वं तदभावेऽपि बोधो नेह निवार्यते so atra kashchit prashnah I am under the understanding that everyone accepts Mahabhashyam including Tarkikas. Probably I don't know exactly if they have ever if do they take Bhashya as Pramana. Probably they do. I'm not sure actually. Sutra yes, Bhashya I'm not sure because but probably because we also take what is a Nyaya Bhashya is taken as a pramana. I mean, it is quoted in several of Vyakarana Granthas, so probably they do. I don't know. Shri Lakshmi Ramanam Naumi Gauri Ramana Rupinam Sphota Rupam Yatas Sarvam Jagadetad Vivartate.